नमस्काराः बन्धवः। तिङन्ते भ्वादिप्रकरणस्य विगते पाठे भूधातोः लोटि लकारे प्रथमपुरुषैकवचने भवतु इति रूपं साधितम् अस्माभिः। जानन्ति भवन्तः यत् अयं लोट् लकारः विद्यादिषु अर्थेषु अपि भवति, किञ्च आशिषि अर्थेऽपि भवति। तत्र विद्यादिषु अर्थेषु लोटि प्रथम पुरुषैकवचने भवतु इति एकम् एव रूपं सिद्धं भवति। तत्तु साधितम् अस्माभिः। किन्तु आशिषि अर्थे लोटि लकारे प्रथम पुरुषैकवचने रूपद्वयं भवति। एकं भवतात् इति रूपम्, अपरं च भवतु इति रूपम्। यतो हि आशिषि अर्थे तु ह्योस्तातङ्गाशिष्यन्यतरस्याम् इति सूत्रेण प्रथम पुरुषैकवचनस्य तोः स्थाने मध्यम पुरुषैकवचनस्य हेः स्थाने च तातङ् आदेशो भवति विकल्पेन। तातङ् पक्षे भवतात् इति रूपं सिद्धं भवति, तातङ्गः अभावे भवतु इत्येव रूपं भवति। तत्र विगते पाठे चर्चा कृता आसीत् यत् अयं तातङ् आदेशः सर्वादेशो भवति। पूर्णस्य तोः स्थाने पूर्णस्य हेः स्थाने भवति। यद्यपि अयम् आदेशः ङित् वर्तते, तथापि ङित्वात् अत्र अन्त्यादेशो न भवति, किन्तु अनेकाल्त्वात् सर्वादेश एव भवति। ग्रन्थे लिखितम् अपि अनेकाल्त्वात् सर्वादेशः। तातङ् आदेशः अनेकाल वर्तते, अनुबन्धलोपे कृते तात इति अवशिष्यते, सोऽयम् अनेकाल। अतः अनेकाल्त्वात् अनेकाल षित् सर्वस्य इत्यनेन सूत्रेण सम्पूर्णस्य स्थानिनः तोः स्थाने आदेशो भवति, तेन भवतात् इति रूपं सिद्धं भवति। तत्र प्रश्नः उपतिष्ठते यत् तातङ् आदेशः अनेकाल्त्वात् सर्वादेशः कथं भविष्यति? अयं तु ङिद् वर्तते, अतः सर्वादेशं बाधित्वा ङिच्च इत्यनेन सूत्रेण अयम् अन्त्यस्यैव आदेशः स्यात्। यतो हि ङिच्च इति परिभाषा अनेकालशित् सर्वस्य इत्यस्याः परिभाषायाः अपवादो वर्तते। यथा अलोन्त्यस्य इत्यस्य अपवादः वर्तते अनेकालशित् सर्वस्य, तथैव अनेकालशित् सर्वस्य इत्यस्य अपवादो वर्तते ङिच्च इति। अपवादस्तु सर्वेभ्यः विधिभ्यः बलवत्तमो भवति। परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषा वर्तते। परात् नित्यं बलवत्, नित्यात् अपि अंतरंगं बलवत्, अंतरंगात् अपि अपवादो बलीयान्। एवं च अपवादः सर्वेभ्यो विधिभ्यो बलवान् बलवत्तमः अस्ति। अतः अत्र अपवादत्वात् अनेकालसित् सर्वस्य इति बाधित्वा ङिच्च इत्यनेन अपवादभूतेन सूत्रेण अन्तस्यैव आदेशः कर्तव्यः। कथम् उक्तम् अनेकाल्त्वात् सर्वादेशः इति
इति प्रश्नः संजायते। स्वयं प्रश्नः स्वयं ग्रंथकृतैव यद्यपि इति शब्देन उत्थापितः। यद्यपि ङिच्च इत्ययम् अपवादः। यह प्रश्नः अस्माभिः कृतः, सः प्रश्नः ग्रंथकारेणापि कृतः। तर्हि एतस्य प्रश्नस्य समाधानं वक्तव्यं। किमस्ति समाधानं? तो समाधानम् अपि ग्रंथकृता उक्तं। तथापि अनन्यार्थज्ञत्वेषु अनङ्गादिषु चरितार्थ इति गुणवृद्धि प्रतिषेध संप्रसारणाद्यर्थतया संभवत् प्रयोजनङ्कारे तातङि मंथरं प्रवृत्तः परेण बाध्यते। इह उत्सर्गापवादयोरपि समबलत्वात्। समाधानम् उच्यते यत् आम् ङिच्च इत्ययम् अपवादः अस्ति। अपवादः बलीयो भवति, बलीयान् भवति, बलवत्तमो भवति। किन्तु अपवादस्य बलवत्वे बीजं किमस्ति? अपवादस्य बलवत्वे बीजम् अस्ति अनवकाशत्वम्। अनवकाशो विधिरपवादो भवति। कः विधिः अपवादः भवति? यः अनवकाशो भवति। यः विधिः यत्र अनवकाशः स विधिः तत्र अपवादो भवति अनवकाशत्वात्। अनवकाशत्वस्य बलवत्वे बीजत्वात्। अपवादः यः बलवान् तस्य बलवत्वे बलवत्व रूपे कारणं किं? हेतुः कः? बलवत्वे हेतुः वर्तते अनवकाशत्वम्। कस्मात् कारणात् भवति अपवादः बलीयान्? यस्मात् कारणात् सः अनवकाशो भवति। अतः ङिच्च इत्ययं विधिः अपवादः वर्तते। कदा अपवादः वर्तते? यदा अयम् अनवकाशो भवति। कुत्र अयम् अनवकाशो भवति? यत्र ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति, एकम् एव प्रयोजनम् अस्ति। किम्? अन्त्यादेश रूपम्। तत्रापि यदि ङित्वात् अन्त्यादेशो न भवेत् तर्हि तत्रापि यदि अनेकाल्त्वात् सर्वादेश एव स्यात् तर्हि ङित्वकरणं व्यर्थं संजायेत। ङित्वे व्यर्थे संजाते ङिच्च इत्यस्य अप्रवृत्तौ ङिच्च इति सूत्रम् अपि व्यर्थं संजायेत, निर्विषयः संजायेत, अथवा सूत्रं निर्विषयं संजायेत। अनवकाशः संजायेत। यः अनवकाशः भवति सः अपवादो भवति। यथा उदाहरणेन जानन्तु, अनङ् ङित् वर्तते एवं अवङ् आनङ् एतादृशाः आदेशाः ङितः सन्ति। तत्र एतेषु आदेशेषु ङित्वस्य प्रयोजनम् एकमेव वर्तते। तत् किम्? अन्त्यादेश रूपम्। अनङ् ङित्वात् अन्त्यादेशो भवति, अवङ् ङित्वात् अन्तादेशो भवति, आनङ् ङित्वात् अन्तादेशो भवति। एतेषु आदेशेषु ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति। अतः एतेषु आदेशेषु यदि ङिच्च इति सूत्रं न प्रवर्तेत
तत्र ङित्वात् यदि अन्तादेशो न विधीयेत तर्हि तेषाम् आदेशानां ङित्वकरणं किंच ङिच्च इति सूत्रम् अपि निष्प्रयोजनं संजायेत। अतः अनवकाशत्वात् एतेषु कार्येषु आदेशेषु ङिच्च इति सूत्रं ङिच्च इति विधिः अनवकाशत्वात् बलवत्वात् अपवादो भवति। अपवादत्वात् अन्त्यादेशं बाधित्वा सर्वादेश एव भवति। अनं सर्वादेशः भवति। अनंसौ इति सूत्रेण सख्युः अंगस्य अनंग आदेशो विहितः स अनंग आदेशः यद्यपि अनेकाल वर्तते तथापि अनेकाल शित सर्वस्य इत्यनेन प्राप्तं सर्वादेशं बाधित्वा ङित्वात् हेतोः ङिच्च इति सूत्रेण अपवादेन किं भवति अन्त्यस्य स्थाने आदेशो भवति। सखेः अन्त्यः इकारः तस्य स्थाने अनङ्गि आदेशे सखन इति रूपं जायते सौ सखा इति सिद्ध्यति। तथैव अवङ् स्फोटायनस्य इत्यनेन गोशब्दस्य विहितः अवङ् आदेशः ङित्वात् सर्वादेशं बाधित्वा ङिच्च इत्यनेन अपवादभूतेन सूत्रेण अन्त्यादेशो भवति। गवाग्रम इति सिद्ध्यति। तथैव आनङ्गादेशः आनङ्गृणितो द्वन्द्वे इति सूत्रेण विहितः। द्विवर्णान्तानां यः द्वन्द्वः तत्र उत्तरपदे परे पूर्वस्य ऋकारान्तस्य आनङ्गादेशो भवति। होता पोतारौ माता पितरौ होतृशब्दे परे होतृशब्दस्य आनङ्गादेशो विहितः स च ङित्वात् अन्त्यस्य ऋकारस्य स्थाने भवति। ऋकारस्य स्थाने आनङ्गादेशे कृते होतान् इति रूपं जातं। नकारस्य न लोपः प्रातिपदिकान्तस्य इति लोपे होता इति रूपं। द्वन्द्वे होता पोतारौ इति रूपं जायते। माता च पिता च माता पितरौ पितृशब्दे उत्तरपदे परे पूर्वस्य मातृशब्दस्य आनङ्गादेशे माता पितरौ इति रूपं सिद्ध्यति। एतेषु ङिच्च इति विधिः अपवादत्वात् सर्वादेशं बाधते। कस्मात् कारणात् बाधते? यतोहि एतेषु ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति। एकमेव प्रयोजनं वर्तते तत् किम् अन्त्यादेशत्वरूपम्। एतादृशानि स्थलानि सन्ति ङिच्च इत्यस्य अपवादस्य उदाहरणानि। कानि स्थलानि? यत्र ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति अन्त्यादेश एव प्रयोजनम् अस्ति इत्येव उच्यते अनेन शब्देन। तथापि अनन्यार्थ ङित्वेषु अनङ्गादिषु चरितार्थः। कः? ङिच्च इत्ययम् अपवादः। चरितार्थः कुत्र चरितार्थः? अनङ्गादिषु। कीदृशाः सन्ति अनङ्गादयः आदेशाः? अनन्यार्थं ङित्वाः। अस्य कः अर्थः? तो अन्यः अर्थः अर्थः अर्थात् प्रयोजनम्। अन्यः अर्थः प्रयोजनम् अस्ति यस्य सः अन्यार्थः। न अन्यार्थः अनन्यार्थः अर्थात् यस्य अन्यत् प्रयोजनं नास्ति सः अनन्यार्थः। तो अनन्यार्थं ङित्वं येषां ते अनन्यार्थं ङित्वाः। येषां ङित्वस्य अन्त्यादेशापेक्षया अन्यत् किमपि प्रयोजनं नास्ति ते सन्ति अनन्यार्थं ङित्वाः। एतादृशाः आदेशाः के सन्ति? अनङ्गादयः। यत्र ङित्वस्य अन्यत् किमपि प्रयोजनं नास्ति अन्त्यादेश एव प्रयोजनम् अस्ति। अनन्यार्थ ङित्वेषु अनङ्गादिषु चरितार्थः ङिच्च इत्ययम् अपवादः।
सावकाश संजाता प्रवृत्ति जाता ङिच्च इति अपवाद शास्त्रस्य अनेकालश्चित् सर्वस्य इति सामान्य शास्त्रं बाधित्वा विशेष सूत्रं वर्तते ङिच्च तत् ङित्वात् अनङ्गादीन आदेशान् अन्त्यादेशान् करोति। तर्हि एतस्य प्रवृत्तिः तातंग विषय कुतो न जायते? तत्र कारणम् उच्यते गुण वृद्धि प्रतिषेध संप्रसारणाद्यर्थतया संभवत् प्रयोजन नकारे तातंगी मंथरम प्रवृत्ता। यतो हि तातंग विषये ङिच्च इति सूत्रं प्रवर्तते तु किन्तु शनैः शनैः प्रवर्तते, मंथरम प्रवर्तते, मंदम मंदम प्रवर्तते। कस्मात् कारणात् मंदम प्रवर्तते? मंद प्रवृत्तौ को हेतुः? तत्र उच्यते अत्र तातंग विषये ङित्वस्य अन्यानि अपि बहूनि प्रयोजनानि सन्ति। ङित्वस्य प्रयोजनानि अनेकानि सन्ति। कानि तानि? क्वचित् गुण निषेधः, क्वचित् वृद्धि निषेधः, क्वचित् संप्रसारणम्। संप्रसारणादि इत्यत्र आदि शब्देन तदतिरिक्तानि अपि प्रयोजनानि सन्ति। यथा उदाहरण पूर्वकं ज्ञायताम्। गुण निषेध प्रयोजनम कुत्र वर्तते? द्विषधातोः लोटि लकारे प्रथम पुरुषैक वचने रूपं भवति द्वेष्टु द्विष्टात्। विधौ द्वेष्टु इति रूपम्, आशिषि द्वेष्टु द्विष्टात् इति रूपद्वयम्। तत्र तोः स्थाने तु ह्योस्तातङ्गाशिष्यन्यतरस्याम् इत्यनेन तातङ्गादेशे तातङ्गः ङित्वात् द्विषधातोः उपधाभूतस्य इकारस्य पुगन्त लघुपधस्य च इत्यनेन यः गुणः प्राप्तः स गुणः किङ्ति च इत्यनेन निषिध्यते। तत्र ङित्वस्य प्रयोजनं गुणनिषेधः। एवमेव क्वचित् वृद्धि निषेधः। यथा अदादौ एव स्तु धातुः वर्तते, यु धातुः वर्तते। अनयोः धात्वोः लोटि लकारे प्रथम पुरुषैक वचने रूपं भवति। किं रूपं भवति? स्तौतु, यौतु। तत्र तु शब्दस्य तातङ्गादेशे तातङ्गः ङित्वात् स्तु शब्दस्य यु शब्दस्य च प्राप्तः यः प्राप्ताया वृद्धि। केन वृद्धिर्भवति? अत्र उतो वृद्धिर्लुकि हलि। उकारान्तस्य धातोः वृद्धिर्भवति उतो वृद्धिर्लुकि हलि इति सूत्रेण। लुक् वर्तते शपः, अधिप्रवृत्तिभ्यः शपः इत्यनेन हलादिः पित् सार्वधातुक प्रत्ययः वर्तते तिः एरुः इति उत्वे कृते तुः इति भवति। हलादौ सार्वधातुके प्रत्यये परे किं भवति? तो उकारान्तस्य धातोः वृद्धिर्भवति। वृद्धौ कृतायां रूपं भवति स्तौतु, यौतु। तत्र तु शब्दस्य आशिषि अर्थे तु ह्योस्तातङ् इत्यनेन तातङ्ग आदेशे कृते तातङ्गः ङित्वात् ङित्व पक्षे तातङ्ग पक्षे वृद्धिर् न भवति। कुतः वृद्धिर्भवति? पीति, पीति सार्वधातुके वृद्धिर्भवति। ङित्व पक्षे ङिच्च पिन्न इति भाष्यात् यह ङित् स पित् न भवति। तो तिपः पित्वे अपि
तदादेशस्य तातंगः ङित्वात् तस्य पित्वं गतम्। तातंगी कृते तिपः पित्वं गतं नष्टम्। इदानीं तातंग पक्षे स्थानी पित् नास्ति। पित्वा भावे किं भवति? वृद्धिर् न भवति। पिति परे वृद्धिर् भवति। तातंग पित् नास्ति, ङित्वात् पित् नास्ति, अतः तस्मिन् परे वृद्धिर् न भवति। तत्र वृद्ध्य भाव। अत्र किङिति च इत्यनेन वृद्धि निषेधो नास्ति, तस्य आवश्यकता एव नास्ति। वृद्धि भवति पिति परे, तातंग ङित् अस्ति, ङित् पित् न भवति, अतः पित्वा भावात् अत्र वृद्धिर् नास्ति, वृद्धिर्न भवितुम् अर्हति। तत्र वृद्ध्य भाव निषेध शब्देन अत्र अभावो ज्ञातव्यः। कुत्र किम् उदाहरणं जातं? स्तुतात्, युतात्, एतयोः उदाहरणयोः वृद्ध्य भावः प्रयोजनम्। क्वचित् गुणनिषेधः दुष्टात् इत्यत्र, क्वचित् वृद्ध्य भावः प्रयोजनम् स्तुतात् युतात् इत्यत्र। एवमेव क्वचित् संप्रसारणं प्रयोजनम्, ङित्वस्य प्रयोजनं संप्रसारणं। कुत्र? वश धातोः वशकान्तौ धातुः वर्तते अधादौ एव, तस्य धातुः लोटि लकारे रूपं भवति वष्टु पुष्टात्। तातंग पक्षे तातंग भावे वष्टु एरुः इत्यनेन ते इकारस्य उकारे कृते वष्टु इति रूपं। लटि वष्टि लोटि प्रथम पुरुषैकवचने वष्टु। तत्र तोः स्थाने तातंग आदेशे कृते तातंगः ङित्वात् तस्मिन् परे वश धातोः संप्रसारणं भवति। ग्रहिज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति वृज्यतीनां इति च नीति परे अपि चात् किति परे अपि ग्रह्यादीनां संप्रसारणं भवति। तग्रह्यादौ वश धातुः परिगणितः वर्तते सूत्रे वष्टि इति शब्देन। वष्टि अर्थात् वश धातुः। वश धातुः तातंगी परे संप्रसारणं भवति। वकारस्य उकारः संप्रसारणाच्च इति पूर्वरूपे वशः तालव्य शकारस्य ब्रस् ब्रस् इति मूर्धन्यादेशे तकारस्य ष्टुत्वे रूपं भवति पुष्टात् वष्टु उष्टात्। अत्र संप्रसारणं प्रयोजनम्। एवमेव संप्रसारणादि शब्देन, संप्रसारणादि इत्यत्र आदि शब्देन किं ग्राह्यं? ईड भाव। ब्रूय धातोः लोटि रूपं भवति प्रथम पुरुषैकवचने ब्रवीतु ब्रूतात्। तो ईट भवति। ब्रुव ईट। हलादेः पितः सार्वधातुकस्य भवति। तिप् अस्ति हलादिः पित् सार्वधातुक संज्ञकः, तस्य ईट आगमे तित्वात् सः आदि अवयवो भवति। ईट आगमे कृते रूपं भवति ब्रवीतु। यथा लटि ब्रवीति तथा लोटि ब्रवीतु इति रूपं। तत्र तोः स्थाने तातंग आदेशो भवति विकल्पेन। सः तातंग ङित् वर्तते, ङित्वात् सः पित् न भवति, अतः पित्वा भावात् तस्य ईट न भवति। पितः हलादेः सार्वधातुकस्य ईड विहितः। तातंग ङित् अस्ति, तस्मात् कारणात् ङिच्च पिन्न इति भाष्यात् सः पित् नास्ति। पित्वा भावात् तस्य ईडागमो न भवति। ईडागमा भावे किं रूपं जायते? ब्रूतात्। तत्र तातंगः ङित्वात् ब्रू शब्दस्य गुणोऽपि न भवति। गुणः प्राप्तः सार्वधातुकार्धातुकयोः इत्यनेन तस्य ङित्वात् किङिति च इति निषेधोऽपि जातः। एवं प्रकारेण तातंगः ङित्वस्य तु
अनेकानि प्रयोजनानि सन्ति अन्त्यादेशापेक्षया। अतः तातंग विषये निच्च इति सूत्रं प्रवर्तते, किंतु शनैः शनैः प्रवर्तते, यतो हि तातंगः ङित्वम् अनवकाशं नास्ति, अचरितार्थं नास्ति। यदि तातंग आदेशः अन्त्यादेशो न भवति ङिच्च इति सूत्रेण, तर्हि तातंगः ङित्वं व्यर्थं न भवति, अपितु तस्य ङित्वस्य अनेकानि प्रयोजनानि सन्ति। तेषु प्रयोजनेषु षट्सु ङिच्च इति सूत्रं प्रवर्तते तु, किन्तु शनैः शनैः प्रवर्तते। शनैः शनैः प्रवृत्तौ बीजं किम्? अनवकाशत्वाभावः। तस्मात् अयं विधिः अपवादः सन्नपि तातंग विषये बलवान् नास्ति, अपितु समबलः अस्ति। अनेकालसित सर्वस्य इत्यनेन सह ङिच्च इति विधिरपि समबलः अस्ति। उभौ विधि समबलौ स्तः। अनेकालसित सर्वस्य इति ङिच्च इति एतौ उभौ अपि विधि समान बलौ स्तः। अत्र ङिच्च इत्यस्य अपवादस्य बलवत्वं बलीयस्त्वं नास्ति। अतः अनवकाशत्वाभावात् उभयोः समान बलवत्वात् किं भवति? द्वयोः प्राप्तौ विप्रतिषेधे परं कार्यं, तुल्यबल विरोधे परकार्यं भवति। यतो हि एतौ तुल्यबलौ स्तः, अतः एतयोः यः परः कः? अनेकालसित सर्वस्य इति स परः एव विधिः प्रवर्तते, न तु ङिच्च इति। अतः अत्र ङिच्च इति अन्त्यादेशं बाधित्वा अनेकाल्त्वात् अनेकालसित सर्वस्य इत्यनेन सर्वादेश एव भवति तातंग इति व्याख्याता पंक्तिः। गुणवृद्धि प्रतिषेध संप्रसारणाद्यर्थतया संभवत् प्रयोजन नकारे। संभवत् प्रयोजन नकारे इत्यस्य एवं प्रकारेण अर्थः कर्तव्यः। संभवन्ति प्रयोजनानि यस्य नकारस्य सः संभवत् प्रयोजन नकारः। संभवन्ति प्रयोजनानि यस्य स संभवत् प्रयोजनः एवं अर्थः क्रियताम्। असंभवत् प्रयोजनः नकारः यस्य स संभवत् प्रयोजन नकारः तातंग इति अन्य पदार्थः। संभवत् प्रयोजनः नकारः अस्ति यस्य स संभवत् प्रयोजन नकारः कः? तातंग। तस्मिन् तातंगी तातंग विषये कथं संभवन्ति प्रयोजनानि? अन्यानि प्रयोजनानि अन्त्यादेशापेक्षया अन्यानि कानि प्रयोजनानि संभवन्ति? तदर्थं पूर्वम् उक्तं गुणवृद्धि प्रतिषेध संप्रसारणाद्यर्थतया। क्वचित् गुण प्रतिषेधः, क्वचित् वृद्धि प्रतिषेधः, क्वचित् संप्रसारणं, क्वचित् च आदिशब्देन ईडभावः इत्यादयः ग्राह्याः। एतानि प्रयोजनानि सन्ति। एतेषु प्रयोजनेषु षट्सु तातंग विषये अयं विधिः ङिच्च इति विधिः मंथरं प्रवृत्तः। न प्रवृत्तः इति न, प्रवृत्तस्तु वर्तते, परन्तु मंथरं शनैः प्रवृत्तः वर्तते। अतः परेण परशास्त्रेण अनेकालसित सर्वस्य इत्यनेन बाध्यते। कथं बाध्यते? ङिच्च इति शास्त्रम् अनेकालसित सर्वस्य इत्यनेन कथं बाध्यते? उच्यते इह उत्सर्गापवादयोरपि समबलत्वात्। तातंग विषये उत्सर्गः यः अनेकालसित सर्वस्य, अपवादः यः ङिच्च इति विधिः, तयोः बलवत्वे तारतम्यं नास्ति, अपितु द्वयोः
बलम समानम अस्ति। उभौ समान बलौ स्तः, अतः समान बलयोः तयोः परत्वात् अनेकालसित सर्वस्य इत्यनेन सर्वादेश एव भवति। सर्वादेशे कृते तो स्थाने तातन्य आदेशे भवतात् इति एकम रूपम जायते आशिषि तातंग अभावे भवतु इत्यपि रूपम जायते। इदानीम् अग्रे वक्तव्यम्। लोटो लंघ्वात्, लोटो लङ इव कार्यम स्यात्। लोटो लंघ्वत् अस्मिन् सूत्रे लोटः इति षष्ठ्येकवचनान्तं पदम्, लंघ्वत् इति वति प्रत्ययान्तः अव्ययम्। तत्र लंघ्वत् इत्यत्र षष्ठ्यन्तात् लङ् शब्दात् वतिः प्रत्ययः वर्तते। तत्र तस्यैव इति सूत्रेण तस्य इव, तस्य मन अर्थात षष्ठ्यन्तात् इव इत्यस्मिन् अर्थे वतिः प्रत्ययो भवति। अतः लंघ्वत् इत्यस्य अर्थः लङः इव, लङः इव इति लंघ्वत्। कस्य भवति लंघ्वत्? लोटः, लोटः लंघ्वत् भवति, अर्थात लोटः स्थाने तानि कार्याणि भवन्ति यानि कार्याणि लङः स्थाने भवन्ति। लङादेशानां प्रत्ययानां यानि कार्याणि भवन्ति तानि कार्याणि लङ्घवत्वात् लोडादेशानां प्रत्ययानाम् अपि स्थाने भवन्ति। ज्ञातः अर्थः? लङ् यः लकारः ङित् वर्तते तस्य लकारस्य ये आदेशाः सन्ति तिवादयः, तेषु तिवादिषु येषां येषां प्रत्ययानां स्थाने ये ये आदेशाः भवन्ति, यानि यानि कार्याणि भवन्ति, तानि तानि कार्याणि लोडादेशानां तिवादीनाम् अपि स्थाने स्युः इति अस्य सूत्रस्य अभिप्रायः। उत्तम लोटो लङ इव कार्यं स्यात्। तेन तेन लङ्घ्वद् भावेन किं भवति? तामादयः सलोपश्च। यथा लङादिषु लकारेषु तसादीनां स्थाने तामादयः आदेशाः भवन्ति, तथैव यद्यपि अयं लोट लकारः ङित् नास्ति, तथापि लङ्घ्वद् भावेन लङ्घ्वत्वातिदेशेन लोडादेशानाम् अपि तिवादीनां स्थाने ते ते आदेशाः भवन्ति। ते के आदेशाः? तामादयः आदेशाः, तां तं त अम् एते आदेशाः। सलोपश्च नित्यं ङितः इत्यनेन उत्तम पुरुषस्य वसः मसः सकारस्य च लोपोऽपि भवति। तामादेश विधायकं सूत्रम् इदानीं वक्तव्यम्। उत्तम पुरुष द्विवचने बहुवचने च सकार लोप विधायकम् अपि सूत्रं वक्तव्यं। तत्सूत्रम् उच्यते तथा हि तास्थास्थमिपां तान् तन् तामः। ङितश्चतुर्णां तामादयः क्रमात् स्युः, अस्य सूत्रस्य अर्थः। तस्थस्थमिपाम् इति षष्ठी बहुवचनान्तम् एकं पदं, तान् तन् तामः इति प्रथमा बहुवचनान्तम् अन्यत् पदं, पूर्वपदं स्थानिबोधकम्, उत्तरपदम् आदेशबोधकम्। तस् थस् थ मिप् एतेषां चतुर्णां प्रत्ययानां स्थाने क्रमेण तां तं त अम् एते चत्वारः आदेशाः भवन्ति। चत्वारः एव स्थानिनः सन्ति, चत्वारः एव आदेशाः सन्ति। अतः स्थान्यादेशयोः समसंख्याकत्वात् यथासंख्यं भवति, संख्याक्रमेण आदेशो भवति। तसः स्थाने ताम् आदेशः, थसः स्थाने तम् आदेशः,
थस्य स्थाने त आदेशः मिपः स्थाने च अम् आदेशो भवति। केषां भवति? केषां तामादीनां केषां तसादीनां तामादयः आदेशाः भवन्ति तत्र उच्यते ङितः। ङितः ङितो ये लकाराः, ये लकाराः ङितः सन्ति। लङ् लिङ् लुङ् लृङ् एते चत्वारः लकाराः ङितः सन्ति। एतेषां चतुर्णां लकाराणाम् आदेशाः ये एते चत्वारः सन्ति तस् थस् थ मिपः तेषां स्थाने क्रमेण तां तं तम् इति आदेशाः भवन्ति। अत्र ङितः इति पदं नित्यं ङितः इति सूत्रात् अनुवृत्तम्। नित्यं ङितः इति सूत्रं पूर्वं वर्तते, तस्मात् ङितः इति पदम् अनुवृत्तम् अस्ति। अतः अस्य सूत्रस्य अयम् अर्थो भवति ङितश्चतुर्णां तामादयः क्रमात् स्युः। अग्रे सकार लोप विधायकम सूत्रम उच्यते नित्यं ङितः। सकारान्तस्य ङिदुत्तमस्य नित्यं लोपः स्यात्। नित्यं ङितः इत्यत्र स उत्तमस्य इति सूत्रात् पदद्वयम् अपि अनुवर्तनीयम्। सः इत्यपि उत्तमस्य इत्यपि। सः इति षष्ठ्येकवचनान्तम् तच्च विशेषणम् उत्तमस्य इत्यस्य। उत्तमस्य इति विशेष्यं, सः इति तस्य विशेषणं। विशेषणे तदन्त विधिर्भवति येन विधिस्तदन्तस्य इति। अतः सः इत्यस्य अर्थो जातः सकारान्तस्य, सकारान्तस्य उत्तमस्य। ङितः इति सूत्रे वर्तते, अतः ङितः सकारान्तस्य उत्तमस्य इत्येवम् अन्वयः कर्तव्यः। तो ङितो ये लकाराः तदादेशाः ये सकारान्ताः उत्तम पुरुष संज्ञकाः। उत्तम पुरुषे सकारान्ताः सन्ति। वस् मस् एतौ प्रत्ययौ, स्तः सकारान्तौ, मिप्तु सकारान्तो नास्ति। एकस्मिन् पुरुषे त्रयः प्रत्ययाः भवन्ति। उत्तम पुरुषे मिप् वस् मस् एते त्रयः प्रत्ययाः सन्ति परस्मैपदे। आत्मनेपदे तु सकारान्तः कोऽपि नास्त्येव। इड् बहि महिङ् इति उत्तम पुरुष संज्ञकाः प्रत्ययाः, तत्र नास्ति सकारान्तः। परस्मैपदे मिप् वस् मस् एतेषु वस् मस् एतौ द्वौ सकारान्तौ स्तः। तयोः अन्त्यस्य सकारस्य लोपो अनेन भवति। लोपो भवति स च अलोन्त्यस्य इति परिभाषया अन्त्यस्य भवति। अतः ङित् यः लकारः लङ् इत्यादि तस्य लकारस्य ये आदेशाः उत्तम पुरुष संज्ञकाः तेषु आदेशेषु यौ सकारान्तौ वस् मस् इति प्रत्ययौ तयोः अन्त्यस्य सकारस्य लोपो भवति इति नित्यं ङितः इति सूत्रार्थः निष्पन्नः। तदुक्तं सकारान्तस्य ङिदुत्तमस्य नित्यं लोपः स्यात्। वैतोऽन्यत्र इत्यतः वा इत्यस्य निवृत्त्यर्थम् अत्र नित्यम् इति उक्तम्। अर्थः अवगतः? अलोन्त्यस्य इति, अलोन्त्यस्य इति परिभाषया सस्य लोपः, सकारान्तस्य यः अन्त्यः वर्णः सकारः तस्य लोपो भवति। अस्य उदाहरणं तु उत्तम पुरुष द्विवचने बहुवचने आगमिष्यति। अग्रे प्रथम पुरुष द्विवचनस्य रूपं साधनीयं भवताम् इति। भूधातोः लोटि लकारे प्रथम पुरुष द्विवचने तसादेशे भू तस् इति स्थिते तसः सार्वधातुक संज्ञायां सार्वधातुकत्वात् कर्तरि शप् इति शपि अनुबंध लोपे भू अ तस् इति स्थितौ शपः सार्वधातुक संज्ञायां
क्षित्वात् तस्मिन् परे भूधातोः उकारस्य स्थाने सार्वधातुकार्धधातुकयोः इत्यनेन गुणे ओकारे कृते ओकारस्य अवादेशे भवतस् इति रूपं जातं यथा लटि साध्यते तथैव लोटि अपि साध्यते। भवतस् इति साधनानन्तरं लोटो लङ्वत् इति सूत्रेण लोटः लङ्वद् भावेन तस्थस्थमिपां तान् तन्तामः इति सूत्रेण तशः स्थाने तामादेशे कृते भवताम् इति रूपं सिद्धं भवति। तामः मकारस्य इत्संज्ञा तु न भवति, न विभक्तौ तुस्माः इत्यनेन निषेधात्। तसः स्थाने सर्वादेशे तामादेशे कृते स्थानिवत्वात् तसः यत् विभक्तित्वं तत् तामि अपि आगच्छति स्थानिवद् भावेन। अतः विभक्तौ तवर्गः सकारः मकारः इत्संज्ञको न भवति। लोटि प्रथम पुरुष द्विवचने भवताम इति रूपं सिद्धम् एवं बहुवचने भवन्तु लड्वत् एव रूपाणि साधनीयानि अन्ते हेरुः इत्यनेन इकारस्य उकारादेशो विधेयः भवन्तु इति रूपं जायते। जानन्ति भवन्तः रूपसिद्धिं। अग्रे मध्यम पुरुषैकवचने किम् अत्रैव विरामो विधेयः समय संजातः तर्हि भवतु अत्रैव विरामः। मम तु इच्छा आसीत् लोट् लकारस्य रूपाणि सर्वाणि साधितानि स्युः, परन्तु यदि समयः नास्ति तर्हि अत्रैव विरामः कर्तव्यः भवतु नाम पुनरपि बन्धवः एकवारम् अनुरुध्यन्ते यत् यदि भवन्तः पाठं शृण्वन्ति तर्हि अत्र श्रुतेषु पाठेषु भवद्भिः काः विसङ्गतयः दृश्यन्ते अनुभूयन्ते तद्विषये अस्मभ्यं सूचनाः कृपया प्रदेयाः। भवतां परामर्शेण वयम् अनुगृहीताः स्यामः। ओम शांति शांति शांति।